सा अस्य देवता इत्यर्थे सा अस्य देवता इत्यर्थे किं भवति? अस्मिन् अर्थे इत्युक्ते सा अस्य देवता इत्यर्थे प्रथमान्तात् अणादयः स्युः। अर्थात् एकदेवताम् उद्दिश्य यत्किमपि यज्ञः हविः यत् करोति तद् तस्याः देवतायाः नाम्ना तस्मात् शब्दात् भवति, तस्मात् प्रातिपदिकात्। उदाहरणेन स्पष्टं भवति, चिन्ता नास्ति, पश्यामः वयं। पश्यतु, इन्द्रो देवता अस्य, इन्द्रो देवता अस्य इति। इन्द्रो देवता अस्य इत्यर्थे इन्द्रो देवता अस्य इति ऐन्द्रम् इति शब्दः। ऐन्द्रं हविः अर्थात् कुत्रचित् हविः अस्ति, कस्यां कां देवताम् उद्दिश्य अस्ति इत्युक्ते ऐन्द्रं हविः इत्युक्ते ऐन्द्रं शब्दात् किं ज्ञातव्यम्? इन्द्रः देवता अस्य हविषः देवता इन्द्रः इति। तर्हि पाशुपदम् इत्यस्य कः अर्थः भवति? पाशुपदम् इत्युक्ते पशुपतिः देवता अस्ति। पशुपतिः देवता अस्ति। न श्रूयते, कापि वदति परन्तु मया न श्रूयते, ध्वनिः नास्ति। पशुपतिः देवता अस्य। पशुपतिः देवता अस्य। बार्हस्पत्यं बृहस्पतिः देवता। बार्हस्पत्यं नाम बृहस्पतिः देवता अस्य। तर्हि एकं पश्यामः वयं। पश्यतु, ऐन्द्रम्, इन्द्रशब्दः, इन्द्रशब्दात् इन्द्रः देवता अस्य इत्यर्थे इन्द्रशब्दात् अण् प्रत्ययः। इन्द्रः देवता अस्य इति इन्द्रशब्दात् अण् प्रत्ययः। इंद्र अण्ण आदिवृद्धि ऐन्द्र अण्ण आ यस्येति च इति अकारलोपः, यस्येति च इति अकारलोपः ऐन्द्र आ ऐन्द्र। तस्मात् सुप्रत्यये अमादेशे ऐन्द्रम् इति रूपं भवति। एवं पशुपतिः देवता अस्य इति पाशुपतं, पशुपति अण्ण, पशुपति आ आदिवृद्धि पाशुपति आ यस्येति च इति इकारलोपः पाशुपत आ पाशुपतम्। बृहस्पति इत्यत्र भेदः अस्ति, कारण तत्र दित्यदित्यादित्यपत्युत्तरपदान्यः इति सूत्रेण तस्य देवता इत्यर्थे ण्यप्रत्ययः भवति। तेन तत्र बार्हस्पत्यम् इति रूपं भवति। यदा वयम् इन्द्रो देवता इत्युक्ते यदा एतस्य आशयः एवमस्ति, यदा इन्द्राय स्वाहा इत्यादिकम् उक्त्वा यः यत् हविः समर्प्यते तस्य किम् अस्ति, तस्य अर्थः ऐन्द्रम् इति, तस्य आशयः ऐन्द्रम् इति उक्त्वा गच्छति। अनन्तरं देवता तदेव त्यज्यमानद्रव्ये उद्देशविशेषः देवता मंत्रस्तुत्या च उभयदापि भवति। अर्थात् देवता शब्दस्य अर्थद्वयम्, उद्देशद्वयम्। एकं तु सामान्यतया देवता इति यज्ञादिदेवताम् उद्दिश्य यत् करोति तद् उद्दिश्य यद् हवनीयं द्रव्यं स्थापयति देवताम् उद्देशविशेषः देवता।
यदा इंद्राय स्वाहा इदं न मम इत्यादिकम् उक्त्वा यत् समर्प्यते तद् वस्तुतः द्रव्यसमर्पणे तद् यद् यां देवताम् उद्दिश्य द्रव्यं समर्पयति इत्यर्थे सा अस्य देवता इति एकम्। अपरं तु देवता शब्दस्य अर्थः अस्ति स्तुत्यात्मकेन मन्त्रेण मन्त्रेण स्तुत्या हविः स्थापयति। हविः स्थापयति तेन सह मन्त्रस्तुतिरपि भवति। तत्रापि देवता अस्ति। तत्र हविष्य इति अस्ति। तत्र यत् काम ऋषिः यस्यां देवतायाम् आर्थपत्यमिच्छन् स्तुतिं प्रयुङ्क्ते तद्दैवतः स मन्त्रो भवति इति निरुक्तम्। निरुक्ते किं भवति? यत् काम ऋषिः यस्यां देवतायाम् आर्थपत्यमिच्छन् स्तुतिं प्रयुङ्क्ते तद्दैवतः स मन्त्रो भवति इति मन्त्रविवरणं निरुक्ते उक्तमस्ति। या तेन उच्यते सा देवता इति अस्ति। या तेन उच्यते सा देवता अर्थात मंत्रद्वारा यस्य उक्तं वो मंत्रस्य देवता अस्ति। क्वचित् मंत्रद्वारा कस्यापि एवम् उक्तं तद् एवम् अस्ति। तर्हि तत्र त्यज्यमान द्रव्ये उद्देश विशेषो देवता मंत्रस्तुत्यापि भवति। मंत्रस्तुत्या भवति चेत् किं भवति? ऐन्द्रः मन्त्रः इति भवति। तत्र ऐन्द्रः मन्त्रः इति ऐन्द्रः मन्त्रः इति पुल्लिङ्गे किमर्थं? तत्र मन्त्रस्तुतिः अस्ति। ऐन्द्रो देवता अस्य मन्त्रस्य इति ऐन्द्रः मन्त्रः। इंद्रो देवता मन्त्राः भवन्ति खलु। एकैकां देवताम् उद्दिश्य मन्त्राः भवन्ति। तर्हि इन्द्रमुद्दिश्य यः मन्त्रः भवति मन्त्रस्तुतिः भवति सः मन्त्रः ऐन्द्रः मन्त्रः। यदि यदि पशुपतिः भवति चेत् पाशुपतः मन्त्रः, बृहस्पतिः भवति चेत् बार्हस्पत्य मन्त्रः। तत्र एकः प्रश्नः। तत्र इदानीं पर्यन्तं वयं सा अस्य देवता इत्यर्थे अण् इति वयम् उक्तवन्तः। अण् प्रत्ययः भवति। परन्तु एकं दृश्यते, एकः शब्दः दृश्यते। आग्नेयो वै ब्राह्मणो देवतया इति एकं वाक्यं दृश्यते। किं वाक्यमस्ति? आग्नेयो वै ब्राह्मणो देवतया इति। अग्निदेवता संबंधी ब्राह्मणमस्ति। अग्निदेवता संबंधी ब्राह्मणमित्यर्थे आग्नेयः इति शब्दः दत्तः। सा अस्य देवता इत्यर्थे अण् प्रत्ययेन भाव्यं। परन्तु अत्र तु ठक् प्रत्ययः दृश्यते। आग्नेय शब्दः ठक् प्रत्ययान्तः शब्दः। ठक् प्रत्ययस्य एय आदेशः भूत्वा आग्नेयः इति शब्दः। तर्हि प्रश्नः कथम् एवं प्रयोगः? अग्निर्देवता सा अस्य देवता इत्यर्थे तु अण् प्रत्ययेन भाव्यं। परन्तु अत्र तु तथा न दृश्यते। तत्र पश्यतु, अत्र अग्नेः हविरुद्देशत्वस्य मन्त्रस्तुत्यत्वस्य वा तदनन्तरम् आग्नेयो वै इति शैशिगो शेषे इति सूत्रलब्धे तदभिमानिकत्वे गम्ये इत्यर्थः। अग्निर्नामयो देवता जातिविशेषः लोकवेदसिद्धः तदभिमानिको ब्राह्मण इति बोधः। आग्नेय शब्दस्य अर्थः एवमस्ति। अग्निर्नाम यो देवता जातिविशेषो लोकवेदप्रसिद्धः। अग्निर्नाम देवता लोके भी प्रसिद्धा अस्ति, वेदे भी प्रसिद्धा अस्ति। तदभिमानिको ब्राह्मणः इति। तत्र कथं
सास्य देवता इत्यस्य अर्थे तद् अभवत् इति प्रश्नः। तर्हि तस्य उत्तरम् उक्तं तद् तथा नास्ति। आग्नेयशब्दः सास्य देवता इत्यर्थे नास्ति। आग्नेयो वै ब्राह्मणो देवतया इति तु शैशिके अर्थे तत्र अस्ति। सा अस्य देवता इति अर्थः नास्ति। तत्र कः अर्थः अस्ति? शैशिकार्थः अस्ति। शैशिके अर्थे शेषे इति सूत्रं। शेषे इति सूत्रेण शैशिकः अर्थः भवति। शैशिकार्थे किं भवति? अग्निशब्दात् कलिशब्दात् च तत्र सर्वत्र ठक् प्रत्ययः विहितः अस्ति, वार्तिकमस्ति। किं वार्तिकं? तत्र दत्तं सर्वत्राग्नि, सर्वत्राग्निकलिभ्याम् इति वार्तिकमस्ति। किमस्ति? सर्वत्र अग्निकलिभ्याम् इति वार्तिकम्। सर्वत्राग्निकलिभ्याम् इति वार्तिकेन किं भवति? तत्र अग्निशब्दात् कलिशब्दात् सर्वत्र ठक् प्रत्ययः भवति। सर्वत्र ठक् प्रत्ययः भवति। तेन कारणेन तत्र आग्नेयः इति शब्दः, ठक् प्रत्ययान्तः शब्दः। दृष्टं साम इति सूत्रे तद् आगतम्। दृष्टं साम इति सूत्रस्य तत्र वार्तिकमस्ति तत् सर्वत्र अग्निकलिभ्याम् इति। सर्वत्र अग्निकलिभ्याम् इति वार्तिकं पूर्वम् आगतमस्ति। तावदेव अस्ति अत्र। कस्येत् इति सूत्रं। कस्येत्, कस्य इत् भवति इति नास्ति। कस्य इति, कस्य इति नास्ति। कस्य इति द्विपदं सूत्रं। कस्य इति द्विपदं सूत्रं। कशब्दस्य इति आदेशः स्यात् प्रत्ययसन्नियोगेन इति सूत्रार्थः। का इति शब्दः स्थानी का। कः ब्रह्म। का इत्युक्ते ब्रह्म शब्दः अस्ति। कः, कः इति शब्दस्य कः इति वर्णः अपि अस्ति, कः इति शब्दः अपि अस्ति। कः इति शब्दस्य अर्थः अस्ति ब्रह्म। तर्हि ब्रह्मा देवता इत्यर्थे को देवता अस्य इति। को इति ब्रह्म का। तर्हि तत्र यदि एवं भवति चेत् तत्र अण् प्रत्ययः अपि भवति। कस्य कशब्दस्य इदादेशः भवति। कशब्दस्य इदादेशः भवति। स्यात् प्रत्ययसन्नियोगेन, प्रत्ययसन्नियोगेन किं भवति? देवतावाची का इति प्रातिपदिकं। तस्मात् षष्ट्यर्थे सास्य देवता इत्यर्थे अण् प्रत्ययः भवति। तेन अण् प्रत्ययस्य सन्नियोगेन साहचर्येण का इत्यस्य इकारादेशः अपि भवति। का इत्यस्य इकारादेशः भवति। की भवति? का की भवति? तत्र पश्यतु। को ब्रह्मा देवता अस्य इति कायं हविः। कायम् इत्युक्ते ब्रह्मा देवता अस्य इत्यर्थे कायम् इति शब्दः। कायम् इति कथं भवति? को इति का। तर्हि कः देवता अस्य, कः देवता अस्य इति तत्र कः देवता अस्य इति विग्रहवाक्यम्। तत्र तस्मिन् अर्थे कस्येत् इति सूत्रेण सास्य देवता, कस्येत् इति सूत्रेण अण् प्रत्ययः भवति, इकारादेशः अपि भवति।
अण् प्रत्ययः अपि भवति इकार आदेशः अपि भवति तर्हि किं भवति कि आ कि आ आदिवृद्धि यस्य दिशा इति लोपात् परत्वात् आदिवृद्धि तर्हि आदिवृद्धि भवति तर्हि कै आ आय आदेशः एचोयो आयावः तर्हि कै इत्यस्य स्थाने आय काय आ काय सुप्रत्यये अमादेशे पूर्वरूपे कायं हविः इति रूपं कायं हविः श्री देवता अस्य श्रीः देवता अस्य श्रायम् इति शब्दः तत्र एकनिमेषः श्री इति शब्दः अस्ति अत्र बहु विवरणमस्ति अहं पूर्णविवरणम् इदानीं न करोमि श्रीः देवता अस्य अण् प्रत्ययः भवति तर्हि श्री आ भवति आदिवृद्धि श्रै आ भवति श्रै भवति अनन्तरम् एजोयवायावः इति आदेशः तत्र तु एतत् नास्ति इ आदेशः नास्ति श्रायम् इति अस्ति श्रायम् श्रीदेवता अस्य तावदेव अस्ति तत्र श्रीदेवता अस्य इति श्रायम् इति शुक्रात् घन् सा अस्य देवता इत्यर्थे शुक्रशब्दात् किं भवति खन् प्रत्ययः भवति खन् प्रत्ययः शुक्रशब्दात् शुक्रः अस्य देवता इत्यर्थे शुक्रशब्दात् सा अस्य देवता इत्यर्थे शुक्रशब्दात् खञ् प्रत्ययः भवति खन् प्रत्ययः भवति तेन किं भवति खन् प्रत्ययस्य किं भवति इय आदेशः भवति इय आदेशः शुक्रशब्दात् खन् नकारस्य संज्ञालोपः शुक्र एचोयव आयनेयनीयः इति सूत्रेण तत्र इय आदेशः तर्हि शुक्र इय यस्य च इति इकारलोपः शुक्र इय शुक्रिय शुक्रिय सुप्रत्यये अमादेशे पूर्वरूपे शुक्रियम् इति रूपं भवति शुक्रियम् शुक्रियम् इति रूपम्